स्वागतमस्ति भवतां सर्वेषामपि अद्यतनकक्षायाम्। कथं सन्ति भवन्तः? कुशलिनः? आम् महोदय। तर्हि नाम गतदिवसे वयं यावत् पठितवन्तः न तावत् तस्य आरम्भात् पूर्वम् एकवारं वयं गणेशवन्दनां कुर्मः। पीपीटी न दृश्यते? एक निमेष। न महोदय। न महोदय। अस्तु, दर्शयामि। अधुना दृश्यते? आम् आम् महोदय। अस्तु, तर्हि वयं आरम्भं कुर्मः। सर्वेषामपि अद्यतनकक्षायां स्वागतमस्ति। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तर्हि कस्यापि स्मरणे अस्ति गतदिवसे किं किं जातमासीत्? आम् महोदय। किम्? गतदिवसे वयं एकवचन बहुवचन बहुवचनं समयः अन्तः बहिः योगे विभक्तिः पठितवन्तः। सम्यक्। तर्हि वयं ततः अग्रे चलामः। नाम अद्य अस्ति सप्तककाराणां वाचनं न कथं तेषां तत्र अहं किञ्चित् बोधितवान् एव आसम्। सर्वेषाम् अत्र प्रश्नवाचकशब्दानां निर्माणं करणीयं न। तर्हि यथा अत्र पश्यन्तु, एकवारं तु वयम् उच्चारयामः। किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम्। वदन्तु। किं, कुत्र, कति, कदा। तर्हि एकमेकं वाक्यं पश्यामः। यथा भवतः नाम किं न, अथवा भवतः विद्यालयस्य नाम किं, भवत्याः पितुः नाम किम्, एवमेव एकम् एकं वाक्यं सर्वेपि वदन्तु। गीता महोदय। आम् महोदय। भवत्याः भगिन्याः नाम किम्? भवत्याः भगिन्याः नाम किम्? शोभनम्। अन्ये? अन्यः?
अनन्तरम् इदानीं किं न इदानीं केवलं किम् अथवा यदि सप्तककाराणाम् एकवारमेव वाचनं कर्तुम् इच्छन्ति चेत् सप्तककाराणामेव वाचनं कुर्वन्ति चेत् सम्यक् भविष्यति न यथा अत्र पश्यन्तु भवतः नाम किम् भवत्याः मातुः नाम किम् अ, भवान् कुत्र गच्छति हा भवती कुत्र निवसति भवत्याः विद्यालयः कुत्र अस्ति एवं प्रकारेण कति भवतः गृहे कति जनाः सन्ति भवत्याः गृहे कति व्यजनानि सन्ति भवतः गृहे अथवा भवतः कार्यालये कति यानानि सन्ति एवं प्रकारेण कति कदा भवान् कदा उत्तिष्ठति भवान् कदा स्नानं करोति भवती कदा पठति एवं प्रकारेण अग्रे अस्ति कुतः भवती कुतः वस्त्रं क्रीणाति भवान् कुतः वस्तूनि आनयति कुतः शाकं स्वीकरोति न कथं गजः कथं चलति बालः कथं वदति अथवा बालः कथं रोदिति युवकः कथं खादति एवं प्रकारेण किमर्थं भवान् किमर्थं विद्यालयं गच्छति भवती किमर्थं चिन्तयति एवमेव वाक्यानि सप्तककाराणाम् एकम् एकं वाक्यं क्रमशः वदन्तु तर्हि सर्वप्रथमं गीता महोदय आं महोदय भवत्याः नाम किम् भवती कुत्र निवसति भवत्याः गृहे कति आसन्दाः सन्ति भवती कदा विद्यालयं गच्छति भवती कुतः लेखनीम् आनयति बालकः कथं चलति जनकः किमर्थं कार्यालयं गच्छति सम्यक् अन्यः अग्रे वदिष्यति विजय दुबे जी महोदय वदतु वाक्यं भवतः नाम किम् भवतः नाम किम् अभवत् नवीनं वाक्यं वदतु नवीनं वदतु न भवान् किं करोति महोदय भवान् भवान् किं करोति सीता किं खादति गंगा नदी कुत्र अस्ति माता कदा भोजनं पाचयति एक वर्षे कति मासाः भवन्ति जलं कुतः पतति सम्यक् राजेशस्य स्वास्थ्यः कथम् अस्ति स्वास्थ्यं राजेशस्य स्वास्थ्यं कथम् अस्ति महोदय राजेशस्य स्वास्थ्यः कथम् अस्ति स्वास्थ्यं महोदय स्वास्थ्यं वयं किमर्थं भोजनं पचामः सम्यक् शोभनं बहु सम्यक् विद्यालयं गच्छति सः किमर्थं विद्यालयं गच्छति न सम्यक् उत्तमं शोभनं धापू चौधरी भवतः पितुः नाम किम् भवान् कुत्र निवसति भवतः गृहे कति दूरवाणी सन्ति भवान् कदा भोजनं करोति भवती कुतः आगच्छति भवती कुतः आगच्छति गजः कथं चलति अत्र गजः कथं चलति इति अभवत् गजः कथं धावति वक्तुं शक्नोति अथवा अन्यं वाक्यं वदन्तु न एवमेव अत्र तु केवलम् उदाहरणार्थं वाक्यानि दत्तानि सन्ति एवमेव भवन्तः नवीनानि वाक्यानि रचयन्तु तदाभ्यासः भवति भवान् किमर्थं वित्तकोशं गच्छति सम्यक् अग्रे कः वदिष्यति ऋषिराजः बालक वदतु आं महोदय
किं करोति त्वं कुत्र न गमिष्यसि न न अत्र किमस्ति त्वं किं करोषि न अथवा भवान् अत्र भवान् योजयति भवान् किं करोति न त्वं योजयति तदा करोषि त्वं किं करोषि आं महोदय त्वं किं करोषि हम्म त्वं कुत्र गमिष्यसि हम्म त्वं गृहे कति तव घटिकाः गृहे सन्ति तव गृहे न किमस्ति अत्र यहाँ आप कह रहे थे ना तव गृहे या तुम यहाँ क्या है आपके घर में ना तर्हि तव गृहे तव गृहे कति घटिकाः सन्ति हम्म त्वं कदा क्रीडसि हम्म त्वं कुतः धावति हम्म बालकः कथं वदति हम्म त्वं भवान किमर्थं कार्यालयं गच्छति गच्छसि त्वं किमर्थं कार्यालयं गच्छसि न सम्यक् त्वम् स्थाने यदि भवान वदति चेत समीचीनं भविष्यति न तुम का प्रयोग कम से कम करें तो अधिक उचित है ना भवान आप न लघु भवेत् नाम कनिष्ठः भवेत् अथवा ज्येष्ठः भवेत् ज्येष्ठेभ्यः तु प्रयोक्तव्यमेव न भवान् नाम भवत् शब्दस्य शब्दरूपस्य प्रयोगं कृत्वा किंतु कनिष्ठः भी अस्ति छोटों का भी सम्मान करेंगे तब वो भी सम्मान वही सीखेंगे और करेंगे भी ना अतः सर्वेभ्यः प्रायशः त्वं आंग्ले तु अस्ति यू आप और तुम दोनों इसीलिए इनको अलग कर दिए मध्यम में न मध्यम पुरुषे त्वं युवाम यूयम उत्तमः पुरुषः अहमस्मि प्रथमः अन्यः न तर्हि अधिकाधिकं आं महोदय सम्यक् समीचीनम् अग्रे वदिष्यति उपासना जी भवत्याः नाम किम्? भवत्या कुत्र आगच्छति? भवती भवत्याः गृहे अत्र भवती कुत्र आगच्छति इति न आगच्छति चेत् कुतः आगच्छति न भवती कुत्र गच्छति अथवा भवती कुत्र पठति भवती कुत्र खादति न आं महोदय भवत्याः गृहे कति गोलदीपाः सन्ति? भवान् कदा खादति? भवती कुत्र आगच्छति? कुतः आगच्छति भवती कुतः आगच्छति? गजः कथं खादति? भवान् किमर्थं कार्यालयं गच्छति? सम्यक् शोभनम् अग्रे वदिष्यति शिक्षा नायक जी अनन्तरं शिवानी तिवारी सज्जिता भवेत् वदतु कृषिकः किं करोति कृषिकः किं करोति कुत्र गच्छति अनन्तरं ते कति मूल्यानि सन्ति शोभनम् वृक्षः कदा फलन्ति वृक्षाः कदा फलन्ति अथवा वृक्षः कदा फलति न एकवचने भवति चेत् वृक्षः कदा फलति बहुवचने वृक्षाः कदा फलन्ति सम्यक् सुन्दरम् अग्रे आं महोदय भवान् कुतः आगच्छति कुक्कुटः कथं चलति त्वं किमर्थं विद्यालयं गच्छति भवान् किमर्थं विद्यालयं गच्छति अस्तु समीचीनम् अग्रे शिवानी जी वदेत् शिवानी तिवारी लता किं खादति राधा कुत्र नृत्यं करोति बस् याने कति जनाः सन्ति कदा विद्यालयस्य अवकाशः कदा भविष्यति रामः कुतः फलं क्रीणाति सः कथं वदति विद्युज्जनः किमर्थं ज्ञानम् अर्जितं करोति विद्युज्जनाः किमर्थं ज्ञानार्जनं कुर्वन्ति
अस्तु शोभनम् उत्तमम् नाम एवमेव नवीनानि वाक्यानि वदिष्यन्ति तदा अभ्यासः भवति अग्रे प्रीति महोदय अथवा शालिनी महोदय आं महोदय वद पूर्वं प्रीति महोदय वदेत् किम् वाक्यानां आं महोदय किं सप्तकाकाराणां भवान् किं खादति कुत्र रमेशः कुत्र गच्छति शोभनम् कति रामस्य कति जनाः सन्ति रामस्य गृहे न ग्रामस्य गृहे कति रामस्य जनाः सन्ति रामस्य अथवा ग्रामे कदा अपि वक्तुं शक्नोति ग्रामे कति जनाः सन्ति न राष्ट्रे कति जनाः सन्ति ग्रामे कदा मातामही कदा आगतवती कदा आगतवती कदा कदा आगतवती आगच्छति न अथवा कदा आगच्छति आगता आगच्छति कुतः फलानि कुतः पतन्ति फलानि कुतः पतन्ति सम्यक् कथं बालमुरली कथं गायति किमर्थं दीपिका किमर्थं हसति सम्यक् उत्तमं सम्यक् प्रकारेण भवती उक्तवती अग्रे अन्यः कोऽपि वक्तुम् इच्छति अथवा अग्रे चलामि मम नाम प्रीति त्वं नाम किम तव नाम किम तव तव नाम नाम किम किम आं महोदय तव नाम किम पुत्री कुत्र गच्छति कति अच्छा अस्य स्यूते कति वस्तूनि सन्ति अस्मिन् स्यूते कति वस्तूनि मतलब सन्ति उसके बैग में मुझे बोलना है तस्य उसके बैग में तस्य न तस्य पुरुषः अस्ति न पुल्लिङ्गे तस्य स्त्रीलिङ्गे तस्याः वदतु तस्याः स्यूते कति वस्तूनि सन्ति सम्यक् शोभनम् कदा अहं कदा पतति भोजनं पचति अहं कदा मैं कितने भोजनं बजे पचामि न अहमस्मि चेत् पचामि पठामि लिखामि गच्छामि खादामि कूर्दामि हसामि न अन्यः अस्ति तदा पचति उत्तिष्ठति तिष्ठति उपविशति हसति क्रीडति गच्छति पिबति न रोदिति एवं प्रकारेण भवति न अग्रे कुतः नया सेंटेंस वदतु चिन्ता मास्तु सम्यक् भविष्यति चेत् तु अहं बोधयामि न यथा पश्यतु कुतः पुत्री कुतः पिक्चर देखती है चलचित्रं पश्यति न तत्र तु भविष्यति पुत्री कुत्र चलचित्रं पश्यति यदा किमपि स्वीकरोति तदा कर्तुं शक्नोति यत्र कुतः न यथा पुत्री कुतः न तत्र तु कुत्र भविष्यति पुत्री कुतः वस्तूनि क्रीडाति अथवा पुत्री कुतः रागं स्वीकरोति एवमेव यत्किमपि स्वीकरोति तस्मिन् विषये कुतः अथवा कुतः आगच्छति पुत्री कुतः आगच्छति कथं त्वं कथं त्वं कथं चलति कथम मीन्स क्या होता है गुरुजी कैसे न उच्चैः शनैः तत्र स्क्रीन् दृश्यते खलु न
सही है आम महोदय दृश्यते महोदय। अस्तु। कथं चलति हम्म। मम किमर्थं भोजनं मम न अहम, अहम किमर्थम भोजनम पचामि पचामि न, जी अथवा नया अहम किमर्थम सेंटेंस भोजनम यही आता ददामि, दिमाग में अहम किमर्थम भोजनम ददामि न, यदा आवाहनं करिष्यति, यदा इच्छति तदा दास्यामि। अस्तु शोभनम्, अग्रे चलामः। अत्र नाम बहुवचनस्य वयं प्रयोगं कुर्मः, यथा गच्छामि, गच्छामः, गच्छामि, वदन्तु। गच्छामः हाँ, आगच्छामि, आगच्छामः। पठामि, पठामः। लिखामि, पठामः लिखामः। खादामि, खादामः। पिबामि, लिखने से पिबामः। हसामि, हसामः। क्रीडामि, क्रीडामः। वदामि, करोमि, कुर्मः, उत्तिष्ठामि, तिष्ठामः। उपविशामि, उपविशामः। उपविशामः। सम्यक्। अधुना ज्ञातवन्तः, वाक्यप्रयोगं कृत्वा पश्यामः कथं वाक्यं भवति न। अहं गच्छामि, वयं गच्छामः, अहं गच्छामि, वयं गच्छामः। अहम् आगच्छामि, वयम् आगच्छामः। अहं पठामि, वयं पठामः। वयं पठामः, अहं लिखामि, वयं लिखामः। सम्यक्, अहं खादामि, वयं खादामः। अहं पिबामि, वयं पिबामः। अहं हसामि, वयं हसामः। वयं हसामः। सम्यक्। नाम अधुना भवन्तः ज्ञातवन्तः चेत् वाक्यानि वक्तुं शक्नुवन्ति न। कः वाक्यं वक्तुमिच्छति, हस्तमुत्थापयेत्। गीता महोदय वदतु। महोदय, महोदय अलग से कर देते हैं तो और अच्छा है, नहीं तो ये भी बोल सकती हैं ना। अहम कार्यं करोमि, वयं कार्यं कुर्मः। अहम विद्यालयं गच्छामि, वयं विद्यालयं गच्छामः। अहम हसामि, वयं हसामः। अहम नमामि, वयं नमामः। अहम नयामि, वयं नयामः। अहम स्वीकरोमि, वयं स्वीकुर्मः। अहम पश्यामि, वयं पश्यामः। अहम गायामि, वयं गायामः। सम्यक्। अग्रे वदिष्यति, नाम यदि एवमपि भवितुं शक्नोति यत् यदा कदा मम अहं किमपि अन्यं पश्यन् भवामि चेत् त्रुटिः भवति चेत् अन्ये यदि पश्यन्ति चेत् बोधयितुं शक्नुवन्ति न। अस्तु, शिक्षानायक जी वदिष्यति। अहं निविशामि, वयं निविशामः। सम्यक्। अहं पठामि, वयं पठामः। अहं अस्तु, शालिनी महोदय।
महोदय अहं पृच्छामि वयं पृच्छामः अहं यच्छामि वयं यच्छामः शोभनम् अहं हम्म। धन्यवादः हाँ, उपासना जी। आं महोदय अहं खादामि वयं खादामः अहं क्रीडामि वयं क्रीडामः अस्तु अहं शोभनम्। पश्यति वयं अहम पश्यामः पश्यामि, हाँ? अहम पश्यामि वयम पश्यामः। शिवानी जी। अहं जानामि वयं जानीमः अहं चलामि वयं चलामः अहं नमामि वयं नमामः शोभनम्। अत्र यथा शिवानी जी उक्तवती जानामि, तत्र जानामः न भवति, जानीमः न। अहं जानामि वयं जानीमः। अहं स्मरामि वदन्तु। अहं वयं स्मरामः। अहं चिन्तयामि वयं चिन्तयामः चिन्तयामः ऋषिराज जी वक्तुम् इच्छति, वदतु। अहं चलति वयं चलतः अहं न। खादामि वयं खादामः हाँ, अहं चलामि वयं चलामः, न चलति न, अहं न चलति न। अहं मैं चलता है, चलामि देखिए वाक्य बोलेंगे मैं चलता है न, सम्यक नास्ति न, मैं चलता हूँ, तर्हि अहम चलामि न। सह चलति, वह चलता है, उसको ये नहीं कहेंगे कि वह चलता हूँ न। तो सह चलामि न, सह चलति, अहम चलामि। सम्यक् शोभनम्, उत्तमः प्रयासः भवतः। अग्रे पश्यामः। समर्थः, समर्थः गच्छति, समर्थः आगच्छति, समर्थः आगतवान्। समर्थः किं कृतवान्? समर्थः आगतवान्। सम्यक्। समर्थः गच्छति, समर्थः गतवान्। समर्थः किं कृतवान्? आगच्छति। समर्थः किं कृतवान्? उपविशति, उपविष्टवान्। उपविशति, उपविष्टवान् तर्हि समर्थः किं कृतवान्? उपविष्टवान्। सम्यक्। महोदय अस्ति अयं न। सरला, सरला गच्छति, सरला गतवती। सरला किं कृतवती? आगतवती। आगच्छति, आगतवती। सरला किं कृतवती? खादति, खादितवती। सरला किं कृतवती? अब इदानीम् अभ्यासं कुर्मः किञ्चित्, अनन्तरं वाक्याभ्यासं। यथा गच्छति, गतवान्। हाँ, गतवान् इति भवति पुल्लिङ्गे न। पुल्लिंग में, पुरुष में वान, स्त्रीलिंगे वती न। तर्हि गच्छति, गतवान्। आगच्छति, पठति, लिखति, खादति, हसति, क्रीडति, पश्यति। अत्र किमस्ति, पश्यवान् न भवति न, दृश् धातुः भवति, अतः अस्य रूपं चलति दृष्टवान्।
पश्यति उक्तवान् दृष्टवान् अत्र वदति उक्तवान् उक्तवान् नाम वद धातुः भवति तथा च वच धातुः भवति मूलरूपेण किमस्ति अत्र प्रसिद्धः अस्ति यत् वदति इत्यस्य उक्तवान् भवति कोऽपि किमपि वक्तुम् इच्छति वा कोऽपि हस्तम् उत्थापितवान् आसीत् अस्तु तर्हि वदति इत्यस्य भवति मूलरूपेण वदितुं न वच धातोः भवति तदा तस्य भवति उक्तवान् न अत्र भवति वद धातोः वदितुं न तुमुन्न क्षम्यताम् अत्र उदितवान् अथवा उदितवती पुल्लिङ्गे उदितवान् स्त्रीलिङ्गे उदितवती वच धातु भवति तत्र उक्तवान् अथवा उक्तवती किन्तु मूलरूपेण अत्र प्रायशः लोके न प्रसिद्धः अस्ति वदति इत्युक्ते उक्तवान् अतः अत्र सामान्यरूपेण यतोहि आरम्भिकः कालः अस्ति किन्तु भवन्तः जानन्तु न आरंभिक काल में है इसलिए आपको ये बता दिया जा रहा है चूंकि यह लोक में प्रसिद्ध है किंतु वद धातु का बनता है उदितवान अथवा उदितवती ये आपकी जानकारी में रहे इसलिए बता दिए वच धातु भवति तदा तस्य भवति नाम वच परिभाषणे तदा तस्य यदा रूपं पश्यामः तवतु तदा तत्र भवति उक्तवान अथवा उक्तवती वच धातु में ठीक चलिए अग्रे चलामः धावती धावितवान् धावितवान् करोति कृतवान् उत्तिष्ठति अत्र उत्तिष्ठवान् नहीं न उत्तिष्ठवान् न भवति उत्थितवान् उत्तिष्ठति उत्थितवान् उपविशति उपविष्टवान् सम्यक् अत्र उपविशति उपविष्टवान् अग्रे अस्ति एकमेकं वाक्यं वयं प्रयोगं कुर्मः वा मन्ये अग्रे पश्यामि एकवारं वाक्याभ्यासः अस्ति वा अस्ति अस्ति अस्तु केवलम् अत्र शीघ्रं शीघ्रं वयं अग्रे चलामः तर्हि पठति स्त्रीलिङ्गे पठति पठितवती लिखति लिखितवती पिबति क्रीडति क्रीडति क्रीडितवती पश्यति दृष्टवती अत्र मन्ये फॉन्ट कारणात् बहवः एवं भवितुं अवगमनं न भवति येषाम् अहम् अतः परिवर्तयामि एक निमेष अधुना मन्ये कस्या समस्या न भविष्यति न पश्यति दृष्टवती अत्र सम्यक् दृश्यते न वदति उक्तवती धावति करोति कृतवती उत्तिष्ठति उत्थितवती उपविशति
सम्यक। अब अधुना अस्य प्रयोगम पश्यामः, मतलब इसका प्रयोग कहाँ होता है। पठितवान, पठितवती, अत्र इन सब का प्रयोग भूतकाल में होता है, जब हो चुका है ना। जो जैसे सह पठति, वह पढ़ता है, सह पठितवान, वह पढ़ चुका है, उसने पढ़ लिया है ना। पढ़ करके जब समाप्त कर दे तो पठितवान। आगच्छति, आता है, आगतवान, आ गया है ना, आ चुका है। तर्हि भूतकाले यत् क्रिया समाप्ता भवति तदा पठितवान, गतवान, पीतवान, खादितवान, न हसितवान, एवमेव पुल्लिंगे स्त्रीलिंगे तथैव वती भवति न, केवलं पठितवती, गतवती, क्रीडितवती, धावितवती, हसितवती न। यथा ह्यः पठितवान, ह्यः न, ह्यः कल, बीता हुआ कल न। पठितवन्तः वयम् अद्य, श्वः, परश्वः, परश्वः, प्रापरश्वः न। अद्य, ह्यः, पर्ह्यः, प्रापर्ह्यः, स्मरणे अस्ति न। आम् महोदय। तर्हि तदेव ह्यः, कल, बीता हुआ कल न। ह्यः पठितवान, बालकः ह्यः पठितवान, बालकः ह्यः क्रीडितवान, युवकः ह्यः खादितवान, अथवा पर्ह्यः, प्रापर्ह्यः अपि वक्तुं शक्नुवन्ति। तथैव ह्यः बालिका ह्यः पाठं पठितवती, युवती ह्यः लेखं लिखितवती, पर्ह्यः सा पर्ह्यः गतवती। कुत्र गतवती? गृहं गतवती न। एवमेव बालिका प्रापर्ह्यः चाकलेहं खादितवती, पीटी उषा स्पर्धायां धावितवती न। एवमेव। हाँ, तर्हि अवगतवन्तः सर्वेपि। चेत् पुल्लिङ्गे अस्ति यः, सः पुरुषः, वान्, स्त्रीलिङ्गे वती। तर्हि एकम् एकं वाक्यं वदन्तु यस्मिन् वान् भवेत् तथा च वती भवेत् न। कः वदिष्यति? गीता महोदय। आम् महोदय। जनकः कार्यालयं गतवान्। यः अहं विषये पठितवती। शोभनं, बहु उत्तमं, सम्यक्। अग्रे वदिष्यति शिक्षा जी। अहं रविवासरे ग्रामतः आगतवती। अहं कार्यं कृतवती। पूर्वे कार्यं कृतवती, अस्तु। तर्हि भवतः भ्राता न आगतवान्? आगतवान्। तर्हि तस्मिन् विषये अपि वदतु। रविवासरे ग्रामतः आगतवान्। वान् नाम वान् वती द्वयस्यपि अभ्यासः भवेत् न। शिवानी जी। विजय दुबे जी। हाँ, ऋषि जी, ऋषि राजः वदिष्यति, बालकः। आम् महोदय। मम भगिनी ग्रामम् आगतवती। ग्रामम् आगतवती न, अथवा ग्रामतः आगतवती। अग्रे भवान् न आगतवान्? भवान् आगतवान्। अस्तु, भवान् आगतवान्, सम्यक्। अग्रे वदिष्यति शालिनी महोदय। हाँ महोदय। पितृभ्यः अहं प्रश्नं पृष्टवान्।
पितृव्यः ह्यः प्रश्नं पृष्टवान्। ह्यः भवती किं पठितवती? वा? पितृभ्यः प्रश्नं अहं पृष्टवान्। पाठं पठ यत् भवती किं पठितवती यत्र? सम्यक् वदतु। जननी बालं ताडितवान्। ह्यः ताडितवान्। जननी ताडितवती। जननी ताडितवती। सम्यक्। अग्रे चलामः। मन्ये ज्ञातवन्तः। अन्यः अस्ति चेत् गतवान् गतवती, किन्तु यदि अत्र एवं सुविधा अस्ति यत्र यत् स्वयमेव अपि गच्छामः तदापि गतवान् अथवा गतवती। पुरुषः अस्ति चेत् गतवान्, स्त्रीलिङ्गे गतवती। न यथा अहं गच्छामि, अहं गतवान्। न स्त्रीलिङ्गे अस्ति चेत् महिला अस्ति तदा अहं गतवती। न अहं खादामि, अहं खादितवान्। न तर्हि अहं नाम स्वीकरोमि, प्रायशः सर्वेपि अवगतवन्तः। अतः यः पुरुषः अस्ति सः आगतवान् अथवा एवं पुल्लिङ्गवाची शब्दं वदिष्यति वाक्यं, तथा च या स्त्री महिला अस्ति न सा वदिष्यति आगतवती, पठितवती, गतवती एवं प्रकारेण। तर्हि सर्वप्रथमं वदिष्यति गीता महोदय, अहं पठामि गीता महोदय। अस्तु, शिक्षाजी वदतु। आं महोदय। अहं पाठं पठितवती। सम्यक्। अस्तु, अधुना गीता महोदय वदतु। अहं लेखं लिखामि। अहं लेखं लिखितवती। शोभनम्। विजयजी। हाँ महोदय। वाक्यं वदतु। महोदय स्क्रीन पे कुछ दिख नहीं रहा है महोदय। नया वाक्य। अहं विद्यालयं गतवान्। अस्तु, सम्यक्। प्रीति महोदय। अहं पितुगृहे गतवती। पितुः गृहं गतवती। अस्तु, सम्यक्। शालिनी महोदय। अहं तरुणी कथां लिखितवती। उत्तमं, शोभनम्। उपासना जी, भवती तर्हि किं कृतवती तस्मिन् विषये पितु वदतु। अहं जलं पीबति। अहं जलं पीतवती। पिबति न अहं पीतवान्, पुल्लिङ्गे पीतवान्, स्त्रीलिङ्गे पीतवती। पुनः वदतु वाक्यम्। अहं जलं पीतवती। ऋषिराजः वदिष्यति। अहं फलं खादितवती। अरे, खादितवती कथं भविष्यति? भवती महिला वा न? न, अहं फलं खादितवान्। अहं फलं खादितवान्। सम्यक्। पुल्लिङ्गः अस्ति, पुरुषः अस्ति न? पुरुष है तो वान्। खादितवान्, पीतवान्, पठितवान्, लिखितवान्, हसितवान्, गतवान् न ज्ञातवान्। तथैव स्त्रीलिङ्गे वती, पठितवती, गतवती, आगतवती, पीतवती, हसितवती, लिखितवती, गीतवती न ज्ञातवती एवं प्रकारेण। धापू चौधरी। अहं संस्कृतं वदितवती। उक्तवती। शिवानी जी। क्रीडितवती। अहं क्रीडां क्रीडितवती। सम्यक्। अग्रे उपासना जी, अंतिम रूपेण वदतु वाक्यम्। अहं दृष्टवती। दृष्टवती। सम्यक्, स्मरणे अस्ति भवत्याः। पश्यामि न इत्यस्य दृष्टवान् अथवा दृष्टवती। शोभनम्। तर्हि एवमेव अग्रेपि वाक्यानि भविष्यन्ति, भवन्तः अभ्यासं कुर्वन्तु। अग्रे संख्याविशेषणानि, लिङ्गभेदः। अत्र लिङ्गभेदानुसारं
चतुर्पर्यन्तम् एकतः चतुर्पर्यन्तं लिङ्गभेदः भवति। लिङ्गभेदः नाम पुल्लिङ्गे अन्या संख्या भवति, स्त्रीलिङ्गे अन्या, तथा च नपुंसकलिङ्गे अन्या संख्या। तो तस्मिन् विषये एव वयं पठिष्यामः। यथात्र पश्यन्तु, एकः बालकः, न सर्वप्रथमम् एक न इत्यस्य पश्यामः, तदा एकः बालकः पुल्लिङ्गे, स्त्रीलिङ्गे एका बालिका, अत्र अथवा इतोपि वाक्यानि वदामि, एकः बालकः, एकः युवकः, एकः छात्रः, एकः चषकः, एकः चमसः। स्त्रीलिङ्गे एका बालिका, एका छात्रा, एका युवती। ईकारान्त मध्ये अपि एका एव भवति। एका युवती, एका नदी, एका घटी, एका सूची, एका द्रोणी। तथैव अत्र एकं पुस्तकम्, एकं फलम्, एकं द्वारम्, एकं व्यजनम्, एकं सङ्गणकम्, एकं शाकम्, एकं फलम्। अग्रे पश्यामः, द्वौ पुरुषौ, द्वौ छात्रौ, द्वौ बालकौ, द्वौ युवकौ, द्वे, एका द्वे, महिला महिले, न तर्हि द्वे महिले, द्वे छात्रे, द्वे बालिके, द्वे रमे। यदि ईकारान्त स्त्रीलिङ्गे अस्ति, यथा नदी, न एका नदी, द्वे नद्यौ, तदा किञ्चित् भिन्नं रूपं चलति, न नदी नद्यौ नद्यः रूपं चलति। यतः द्वे नद्यौ, द्वे घट्यौ, द्वे शोधन्यौ, द्वे सूच्यौ। नपुंसकलिङ्गे अपि द्वे एव भवति। कथं तर्हि ज्ञानं भविष्यति? अत्र यः अन्यः शब्दः भविष्यति, तेन माध्यमेन ज्ञानं भविष्यति यत् नपुंसकलिङ्गशब्दः अस्ति, यथा फलं, शाकं, वृक्, द्वारम् इत्यादिकं, एतेन ज्ञानं भविष्यति यत् अत्र अस्ति नपुंसकलिङ्गस्य द्वे। महिला महिले, महिले रमे, छात्रे इत्यादिकं भवति चेत् स्त्रीलिङ्गस्य घट्यौ नद्यौ द्वे। फलं फले फलानि। फलं फले फलानि, एकं फलं, द्वे फले, द्वे पुस्तके, द्वे छात्रे, द्वे छात्रे न द्वौ छात्रौ, तत्र पुल्लिङ्गे भवति, द्वे व्यजने, द्वे सङ्गणके, द्वे याने, त्रयः दीपाः, त्रयः गोलदीपाः, त्रयः दण्डदीपाः, त्रयः वक्रदीपाः, यत्किमपि दीपाः, न नेयदीपाः। तर्हि त्रयः, त्रयः पुरुषाः, त्रयः युवकाः, त्रयः बालकाः, त्रयः छात्राः। तिस्रः पेटिका, पेटिके, पेटिकाः, एका पेटिका, द्वे पेटिके, तिस्रः पेटिकाः, एका महिला, द्वे महिले, तिस्रः महिलाः, एका बालिका, द्वे बालिके, तिस्रः बालिकाः। ईकारान्त स्त्रीलिङ्गे मध्ये भवति चेत्, यथा नदी नद्यौ नद्यः, एका नदी, द्वे नद्यौ, तिस्रः नद्यः, तिस्रः, तिस्रः नद्यः, तिस्रः घट्यः, तिस्रः सूच्यः। त्रीणि, एकं द्वे त्रीणि, एकं पुस्तकं, द्वे पुस्तके, त्रीणि पुस्तकानि, त्रीणि चित्राणि, एकं चित्रं, द्वे चित्रे, त्रीणि चित्राणि। अग्रे अस्ति चत्वारः मार्गाः, चत्वारः पुरुषाः, चत्वारः युवकाः, एवमेव चत्वारः। अत्र यथा तिस्रः तथैव अत्र चतस्रः, चतस्रः पत्रिकाः, चतस्रः पेटिकाः, चतस्रः घट्यः, चतस्रः शोधन्यः, चतस्रः नद्यः। चत्वारि, चत्वारि गृहाणि, चत्वारि पुष्पाणि, चत्वारि फलानि, चत्वारि पुस्तकानि, चत्वारि यानानि। सर्वेपि मन्ये ज्ञातवन्तः? एकवारं पुनः बोधयामि। यथा एकः बालकः, द्वौ बालकौ, त्रयः बालकाः, चत्वारः बालकाः। नाम बहुवचने तीन या तीन से अधिक होते हैं, तर्हि बहुवचने भवति चेत् दीपाः दीपाः तथैव भविष्यति। केवलं संख्याभेदः किञ्चित् भवति। युवकः, एकः युवकः, द्वौ युवकौ, त्रयः युवकाः, चत्वारः युवकाः।
एका बालिका द्वे बालिके तिस्रः बालिकाः चतस्रः बालिकाः अथवा एका युवती द्वे युवत्यौ तिस्रः युवत्यः चतस्रः युवत्यः दोनों में युवत्यः रहेगा ना बहुवचने तथैव भवति केवलम् अत्र संख्या परिवर्तनं भवति संख्या विशेषणस्य एकं पुस्तकं द्वे पुस्तके त्रीणि पुस्तकानि चत्वारि पुस्तकानि ज्ञातवन्तः सर्वेपि आम् महोदय तर्हि किञ्चित् वयं अभ्यासं कुर्मः तर्हि यः वक्तुम् इच्छति हस्तं गीता महोदय हस्तम् उत्थापितवती अस्ति तर्हि क्रमशः पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च एकमेकं वाक्यं नाम वदतु एकः नायकः द्वौ नायकौ त्रयः नायकाः चत्वारः नायकाः एका शाटिका द्वे शाटिके तिस्रः शाटिकाः चतस्रः शाटिकाः एकं सोपानं द्वे सोपाने त्रीणि सोपानानि चत्वारि सोपानानि शोभनम् उत्तमम् उत्तमप्रकारेण भवती उक्तवती शिक्षा जैन सोपानम का क्या? सोपानम् इत्युक्ते नाम सीढ़ी सीढ़ी स्टेप्स हाँ महोदय। एकः बालः एका शिक्षिका एकं सङ्गणकं द्वौ रामौ द्वे लते द्वे फले त्रयः धावकाः त्रिस्रः महिलाः त्रीणि व्यजनानि चत्वारः वैज्ञानिकाः चतस्रः नद्याः चत्वारि फलकानि चतस्रः नद्यः नद्यः एव नद्याः न भवति नद्याः नाम षष्ठी विभक्तौ न यथा नद्याः नाम किं नद्याः नाम गंगा नद्य तिस्रः अथवा चतस्रः नद्यः सन्ति तिस्रः नद्यः सन्ति गंगा यमुना सरस्वती च तिस्रः नद्यः सन्ति न तर्हि नद्याः इति न नद्यः शोभनं सम्यक् प्रकारेण उक्तवती महोदय नद्या लघु और अपि दीर्घ होगा कि लघु होगा नद्यः न नद में केवल यकार जोड़ देना है या करेंगे और विसर्ग नद्यः न जैसे विद्यालय का द्या रहता है तो उसमें विद्या है विद्या नहीं करना है केवल द्या अकेले रहेगा ह्रस्व आकार ही न नद्यः यथा सूची सूच्यः न सूच्याः न सूच्याः करेंगे तो षष्ठी विभक्ति हो गई यथा बालिका बालिकायाः तथैव नद्याः बालिकायाः नाम किं नद्याः नाम किं सूच्याः नाम किं घट्याः नाम किं न अतः ह्रस्व आकारः केवलम् हाँ शिवानी जी एकः व्याघ्रः द्वौ व्याघ्रौ एकः त्रयः व्याघ्रः व्याघ्राः। एकः भवती उक्तवती आसीत् एकं व्याघ्र महोदय अहं तु एकः व्याघ्रः एव वदति अस्तु तर्हि मम श्रवणे एव दोषः स्यात् हाँ वदतु अग्रे चत्वारः व्याघ्राः एका भगिनी द्वे भगिन्यौ तिस्रः भगिन्यः चतस्रः भगिन्यः भगिन्यः एकं मित्रं द्वे मित्रे त्रीणि मित्राणि चत्वारि मित्राणि सम्यक् अग्रे वदिष्यति ऋषिराज यः वाक्यं वदिष्यति वदति अथवा तेभ्यः अहम् अवसरं ददामि न एकः पुरुषः एकः शिक्षिकः एकं फलं अतः स्त्रीलिङ्गे तु उक्तवान् एव न एका शिक्षिका न द्वौ रामौ शोभनम् द्वे बालिके शोभनम् उत्तमम् द्वे फले त्रयः घटिकाः
त्रयः घटाः। त्रयः घटाः हम्म, तिस्रः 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 नद्याः नद्यः, तिस्रः नद्यः। तिस्रः नद्यः हम्म, त्रीणि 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 पुस्तकानि शोभनम्। चत्वारः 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 शिक्षकाः, अध्यापकः अध्यापकाः, बहुवचने अस्ति न? चत्वारः अध्यापकाः। चत्वारः अध्यापकाः चतस्रः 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 पेटी नहीं हाँ चतस्रः पेटिकाः सम्यक्। चत्वारि चत्वारि फलानि चत्वारि फलानि। बहु उत्तमं, बहु शोभनम्। उत्तमप्रकारेण पश्यतु, एकमपि वाक्यं प्रायशः मन्ये सम्यक् न उक्तवान्। उत्तमः बालकः अयम्। अग्रे शालिनी महोदय वदेत, अनन्तरम् अग्रे चलामः। आम् महोदय। एकः आलयः, हम्म, द्वौ आलयौ, त्रयः आलयः, आलयाः। आलयाः, हम्म, चतुर्वारः आलयाः, चत्वारः आलयाः। सम्यक्। एका कुञ्चिका, द्वौ कुञ्चिके, द्वे कुञ्चिके, द्वे कुञ्चिके, द्वे कुञ्चिके, तिस्रः तिस्रः कुञ्चिकाः, तिस्रः वदतु सम्यक्। तिस्रः। तिस्रः हम्म, कुञ्चिकाः, सम्यक्। चतस्रः चतस्रः कुञ्चिकाः, सम्यक्। एकं पर्णं, हम्म, द्वे पर्णे, त्रीणि पर्णानि, चत्वारि पर्णानि। चत्वारि पर्णानि। नानि न भवति, अत्र णकारः भवति न? चत्वारि पर्णानि, त्रीणि पर्णानि न? सम्यक्, उत्तमम्। अग्रे चलामः। विद्यालयः कः अस्ति? विद्यालयः अस्ति अब अधुना शीघ्रं शीघ्रं वदन्तु। मयूरः कः अस्ति? चित्रोष्ट्रः कः अस्ति? गर्दभः कः अस्ति? वृक्षः कः अस्ति? मार्गः कः अस्ति? स्यूतः कः अस्ति? बालकः कः अस्ति? अच्छा, बालकः किं करोति? बालकः किं करोति? अश्वः किं करोति? अश्वः धावति। सम्यक्। गजः किं करोति? गजः चलति। सम्यक्, समीचीनम्। अग्रे वदिष्यति। व्याघ्रः किं करोति? व्याघ्रः गर्जति। सम्यक्। हरिणः किं करोति? हरिणः धावति। हाँ। शुकः किं करोति? फलं खादति। शुकः। सम्यक्, शोभनम्, उत्तमम्। काकः किं करोति?
काकः उड्डयते हाँ, काकः डयते अपि भवति उड्डयते अपि भवति, द्वयमपि समीचीनम्। बालकः किं करोति? बालकः बालकः क्षालयति अथवा प्रक्षालयति। बालकः हस्तं प्रक्षालयति। सम्यक्, उत्तमम्। ओहो, बालकः किं करोति? रोदिति, रोदिति। बालकः रोदिति, रोदति न भवति, रोदिति। वदति। पुरुषः किं करोति? पुरुषः वदति। सम्यक्, शोभनम्। पुष्पम् किम् अस्ति? पुष्पमस्ति पुष्पम् अस्ति। सम्यक्, शोभनम्। किम् अस्ति? पुस्तकम् अस्ति। समीचीनम्। किम् अस्ति? मन्दिरम् अस्ति। सम्यक्, समीचीनम्। किम् अस्ति? मानचित्रम् अस्ति। सम्यक्। का अस्ति? बालिका किं करोति? बालिका हसति। सम्यक्। बालिका किं करोति? बालिका पठति। महिला किं करोति? महिला पश्यति। अग्रे, महिला किं करोति? का अस्ति? लेखनी अस्ति। अद्य समाप्तं कृत्वा एव चलिष्यामः। युवती किं करोति? युवती पिबति। नर्तकी किं करोति? नर्तकी नृत्यति। सम्यक्, समीचीनम्। युवती, युवती किं करोति? युवती पश्यति। पुत्री किं करोति? पुत्री गायति समीचीनम्। काकः किं करोति? डयते अथवा उत् उपसर्गं योजयित्वा उड्डयते अपि कर्तुं शक्नुमः न? एतत् तु जातमेव न? तर्हि पारद्वयम् अस्ति, यतः डिलीट् कुर्मः। पुनः किमर्थम् आगच्छति? तर्हि वयं शान्तिमन्त्रम् उक्त्वा विरमामः। अन्यस्य कस्यापि कोऽपि प्रश्नः अस्ति चेत् अनन्तरं प्रष्टुं शक्नोति। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः। पुनर्मिलामः। नमो नमः। नमो नमः।